उत्तिष्ठ सामीरि पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिसार्दूलं कर्तव्यं भक्तपालनम्। उत्तिष्ठोत्तिष्ठ कीसेश उत्तिष्ठ विजयध्वजाः। उत्तिष्ठ हनुमान् वीर त्रैलोक्यं मङ्गलं कुरु। श्रीरामनाम जपसीदुर सप्रमोद सीतामनोहर पदाम्बुज भक्तियुक्त। श्रीरामकार्य सफलीकृत कीर्तिसान्द्र श्रीरामदूत हनुमान् तव सुप्रभातम्। उत्तिष्ठ कीसपति रुग्मरुचिप्रदीप्त उत्तिष्ठ केसरी तनुज महोरुतेज। उत्तिष्ठ भक्तिजनपालन काङ्क्षितात्मन् श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीकण्ठवीर्यजनिताद्भुतदेवमौले ओङ्काररूपमहितोन्मातशील। षड्बीजवर्णललितामलदिव्यकीर्ते श्रीरामदूत हनुमान् तव सुप्रभातम्। क्रोडास्ववानरमृगेन्द्रकागेन्द्रकण्ठ पञ्चास्वभासखणशाश्वतदेवदेव। पिङ्गाक्षवीणकृपामृतवारिरासे श्रीरामदूत हनुमान् तव सुप्रभातम्। रक्तपिशाच भयभूतमहर्तिनाश विद्यायुरैश्वर्यफलारिशयप्रदाता। प्रत्यक्षदेव नरकामितपारिजात श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीललिताञ्जलिसमुद्भवरत्नदीपा कीशेषकेसरि महोदयपुत्ररत्न। वायुर्वरात्मज महर्णिसुराशिसेव्य श्रीरामदूत हनुमान् तव सुप्रभातम्। सापास्वशिष्य सकलान्तरवेदवेद्य सुग्रीवमित्रदशकण्ठमदावहर्तः। सौमित्रजीवितताम्बुजपूर्णसोमा श्रीरामदूत हनुमान् तव सुप्रभातम्। उल्लङ्घ्य सिन्धुशिलिम्पममानतुल्यं सीतापतिविपुलशोकनिवारणनाद्यं। विश्वशाकल्पितसमर्पितज्ञानमुद्र श्रीरामदूत हनुमान् तव सुप्रभातम्। भक्तार्तिदूरदुरितौषनिवारणनाड्याः मोक्षप्रदायकसुमन्त्रसुदिव्यमाना। विश्वासभक्तजनवेष्टिततगेहदीपा श्रीरामदूत हनुमान् तव सुप्रभातम्। मौलिन्द्रदिव्यगणवेष्टितसन्निधाना बिल्वप्रसूनसमलङ्कितपादयुग्माः। आश्रिक्प्रणामसुह असिस्वेकरुष्मा श्रीरामदूत हनुमान् तव सुप्रभातम्। नित्यं स्मरामि कपिनायकमूर्तिदूर्तं नित्यं स्मरामि रघुनाथपदारविन्दं। नित्यं स्मरामि भवदीयमनोज्ञकीर्तिं श्रीरामदूत हनुमान् तव सुप्रभातम्। सन्दीप्तिहेमनिभवर्णतनुविलासा बालार्कसन्निभमुखाम्बुजदिव्यभासा। मन्दारहरमणिहारसमञ्चिताङ्गा श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीस्पाराविन्दुनिपीडीकृतनीरजाताः तत्तुल्य। तुल्यमानितसुलोचनदृष्टिसौम्याः अस्मिन्नातेन कृपया पवमानसूनुः। श्रीरामदूत हनुमान् तव सुप्रभातम्। अस्मित्कुटुम्बपरिपालनकाङ्क्षितात्मन् मां पाहि पाहि निरतं निजभक्तपोषा। स्वीकार मां सदुपचारसुपूजनैष्य श्रीरामदूत हनुमान् तव सुप्रभातम्। उन्मील्य नेत्रयुगलं निजदासपोषं निर्मूल्य भक्तजनदैन्यमयूकपालिं सम्भाव्य मामकविचारविदूरकार्यं श्रीरामदूत हनुमान् तव सुप्रभातम्। प्रातर्नमामि शरणागतरक्षणाङ्कं दुर्वारशत्रुजनभीकरमूर्तिमन्तम् अस्मिन् मनोकुमुदपूर्णशशाङ्करूपं श्रीरामदूत हनुमान् तव सुप्रभातम्। ब्रह्मेन्द्रदिक्पतिसुरासि महर्षयास्ते ब्रह्मात्मः सह सुभक्तमुनीन्द्रवर्य गेहन्तिकेति वहि पूजानवास्तु युक्ताः श्रीरामदूत हनुमान् तव सुप्रभातम्। ह्रीङ्काररूप अरुणाननविश्वरूप प्रत्यूषवाज्ञनिनदैः शृणु मन्दिरातं शीघ्रं प्रसीद सुगुणाकर दीनवन्दो श्रीरामदूत हनुमान् तव सुप्रभातम्। ॐ श्री आञ्जनेय स्वामी सुप्रभातं सम्पूर्णम्। उत्तिष्ठोत्तिष्ठ सामीरि पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिसार्दूलं कर्तव्यं भक्तपालनम्। उत्तिष्ठोत्तिष्ठ कीसेश उत्तिष्ठ विजयध्वजाः। उत्तिष्ठ हनुमान् वीर त्रैलोक्यं मङ्गलं कुरु। श्रीरामनाम जपसीदुरसप्रमोद सीतामनोहर पदाम्बुज भक्तियुक्त श्रीरामकार्य सफलीकृत कीर्तिसान्द्र श्रीरामदूत हनुमान् तव सुप्रभातम्। उत्तिष्ठ कीसपति रुग्मरुचिप्रदीप्ता उत्तिष्ठ केसरी तनुज महोरुतेज उत्तिष्ठ भक्तिजनपालन काङ्क्षितात्मन् श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीकण्ठवीर्यजनिताद्भुतदेवमौले ओङ्काररूपमहितोन्मातशील षड्बीजवर्णललितामलदिव्यकीर्ते श्रीरामदूत हनुमान् तव सुप्रभातम्। क्रोडास्ववानरमृगेन्द्रकागेन्द्रकण्ठ पञ्चास्वभासखणशाश्वतदेवदेव पिङ्गाक्षवीणकृपामृतवारिरासे श्रीरामदूत हनुमान् तव सुप्रभातम्। रक्तपिशाच भयभूतमहर्तिनाश विद्यायुरैश्वर्यफलारिशयप्रदाता प्रत्यक्षदेव नरकामितपारिजात श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीललिताञ्जलिसमुद्भवरत्नदीपा कीशेषकेसरि महोदयपुत्ररत्न वायुर्वरात्मजमहर्निसुराशिसेव्य श्रीरामदूत हनुमान् तव सुप्रभातम्। सापास्वशिष्य सकलान्तरवेदवेद्य सुग्रीवमित्रदशकण्ठमदावहर्तः सौमित्रजीवितताम्बुजपूर्णसोमा श्रीरामदूत हनुमान् तव सुप्रभातम्। उल्लङ्घ्य सिन्धुशिलिम्पममानतुल्यं सीतापतिविपुलशोकनिवारणनाद्यं विश्वशाकल्पितसमर्पितज्ञानमुद्र श्रीरामदूत हनुमान् तव सुप्रभातम्। भक्तार्तिदूरदुरितौषनिवारणनाड्याः मोक्षप्रदायकसुमन्त्रसुदिव्यमाना विश्वासभक्तजनवेष्टिततगेहदीपा श्रीरामदूत हनुमान् तव सुप्रभातम्। मौलिन्द्रदिव्यगणवेष्टितसन्निधाना बिल्वप्रसूनसमलङ्कितपादयुग्माः आश्रिक्प्रणामसुह असिस्वेकरुष्मा श्रीरामदूत हनुमान् तव सुप्रभातम्। नित्यं स्मरामि कपिनायकमूर्तिदूर्तं नित्यं स्मरामि रघुनाथपदारविन्दं नित्यं स्मरामि भवदीयमनोज्ञकीर्तिं श्रीरामदूत हनुमान् तव सुप्रभातम्। सन्दीप्तिहेमनिभवर्णतनुविलासा बालार्कसन्निभमुखाम्बुजदिव्यभासा मन्दारहरमणिहारसमञ्चिताङ्गा श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीस्पाराविन्दुनिपीडीकृतनीरजाताः तत्तुल्यमानितसुलोचनदृष्टिसौम्याः अस्मिन्नातेन कृपया पवमानसूनुः श्रीरामदूत हनुमान् तव सुप्रभातम्। अस्मित्कुटुम्बपरिपालनकाङ्क्षितात्मन् मां पाहि पाहि निरतं निजभक्तपोषा स्वीकार मां सदुपचारसुपूजनैष्य श्रीरामदूत हनुमान् तव सुप्रभातम्। उन्मील्य नेत्रयुगलं निजदासपोषं निर्मूल्य भक्तजनदैन्यमयूकपालिं सम्भाव्य मामकविचारविदूरकार्यं श्रीरामदूत हनुमान् तव सुप्रभातम्। प्रातर्नमामि शरणागतरक्षणाङ्कं दुर्वारशत्रुजनभीकरमूर्तिमन्तं अस्मिन्मनोकुमुदपूर्णशशाङ्करूपं श्रीरामदूत हनुमान् तव सुप्रभातम्। ब्रह्मेन्द्रदिक्पतिसुरासि महर्षयास्ते ब्रह्मात्मः सह सुभक्तमुनीन्द्रवर्य गेहन्तिकेति वहि पूजानवास्तु युक्ताः श्रीरामदूत हनुमान् तव सुप्रभातम्। ह्रीङ्काररूप अरुणाननविश्वरूप प्रत्यूषवाज्ञनिनदैः शृणु मन्दिरातं शीघ्रं प्रसीद सुगुणाकर दीनबन्धो श्रीरामदूत हनुमान् तव सुप्रभातम्। ॐ श्री आञ्जनेय स्वामी सुप्रभातं सम्पूर्णम्। ॐ। उत्तिष्ठ सामीरि पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिसार्दूलं कर्तव्यं भक्तपालनम्। उत्तिष्ठोत्तिष्ठ कीसेश उत्तिष्ठ विजयध्वजाः। उत्तिष्ठ हनुमान् वीर त्रैलोक्यं मङ्गलं कुरु। श्रीरामनाम जपसीदुरसप्रमोद सीतामनोहर पदाम्बुज भक्तियुक्त। श्रीरामकार्य सफलीकृत कीर्तिसान्द्र श्रीरामदूत हनुमान् तव सुप्रभातम्। उत्तिष्ठ कीसपति रुग्मरुचिप्रदीप्ता। उत्तिष्ठ केसरी तनुज महोरुतेज। उत्तिष्ठ भक्तिजनपालन काङ्क्षितात्मन् श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीकण्ठवीर्यजनिताद्भुतदेवमौले ओङ्काररूपमहितोन्मातशील। षड्बीजवर्णललितामलदिव्यकीर्ते श्रीरामदूत हनुमान् तव सुप्रभातम्। क्रोडास्ववानरमृगेन्द्र कागेन्द्रकण्ठ पञ्चास्वभासखणशाश्वतदेवदेव। पिङ्गाक्षवीणकृपामृतवारिरासे श्रीरामदूत हनुमान् तव सुप्रभातम्। रक्तपिशाच भयभूतमहर्तिनाश विद्यायुरैश्वर्यफलारिशयप्रदाता। प्रत्यक्षदेव नरकामितपारिजात श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीललिताञ्जलिसमुद्भवरत्नदीपा कीशेषकेसरि महोदयपुत्ररत्न। वायुर्वरात्मज महर्णिसुराशिसेव्य श्रीरामदूत हनुमान् तव सुप्रभातम्। सापास्वशिष्य सकलान्तरवेदवेद्य सुग्रीवमित्रदशकण्ठमदावहर्तः। सौमित्रजीवितताम्बुजपूर्णसोमा श्रीरामदूत हनुमान् तव सुप्रभातम्। उल्लङ्घ्य सिन्धुशिलिम्पममानतुल्यं सीतापतिविपुलशोकनिवारणनाद्यं। विश्वशाकल्पितसमर्पितज्ञानमुद्र श्रीरामदूत हनुमान् तव सुप्रभातम्। भक्तार्तिदूरदुरितौषनिवारणनाड्याः मोक्षप्रदायकसुमन्त्रसुदिव्यमाना। विश्वासभक्तजनवेष्टिततगेहदीपा श्रीरामदूत हनुमान् तव सुप्रभातम्। मौलिन्द्रदिव्यगणवेष्टितसन्निधाना बिल्वप्रसूनसमलङ्कितपादयुग्माः। आश्रिक्प्रणामसुह असिस्वेकरुष्मा श्रीरामदूत हनुमान् तव सुप्रभातम्। नित्यं स्मरामि कपिनायकमूर्तिदूर्तं नित्यं स्मरामि रघुनाथपदारविन्दं। नित्यं स्मरामि भवदीयमनोज्ञकीर्तिं श्रीरामदूत हनुमान् तव सुप्रभातम्। सन्दीप्तिहेमनिभवर्णतनुविलासा बालार्कसन्निभमुखाम्बुजदिव्यभासा। मन्दारहरमणिहारसमञ्चिताङ्गा श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीस्पाराविन्दुनिपीडीकृतनीरजाताः तत्तुल्य। दिव्यमानितसुलोचनदृष्टिसौम्याः अस्मिन्नातेन कृपया पवमानसूनुः। श्रीरामदूत हनुमान् तव सुप्रभातम्। अस्मित्कुटुम्बपरिपालनकाङ्क्षितात्मन् मां पाहि पाहि निरतं निजभक्तपोषा। स्वीकार मां सदुपचारसुपूजनैष्य श्रीरामदूत हनुमान् तव सुप्रभातम्। उन्मील्य नेत्रयुगलं निजदासपोषं निर्मूल्य भक्तजनदैन्यमयूकपालिं सम्भाव्य मामकविचारविदूरकार्यं श्रीरामदूत हनुमान् तव सुप्रभातम्। प्रातर्नमामि शरणागतरक्षणाङ्कं दुर्वारशत्रुजनभीकरमूर्तिमन्तम् अस्मिन्मनोकुमुदपूर्णशशाङ्करूपं श्रीरामदूत हनुमान् तव सुप्रभातम्। ब्रह्मेन्द्रदिक्पतिसुरासि महर्षयास्ते ब्रह्मात्मः सह सुभक्तमुनीन्द्रवर्य गेहन्तिकेति वहि पूजानवास्तु युक्ताः श्रीरामदूत हनुमान् तव सुप्रभातम्। ह्रीङ्काररूप अरुणाननविश्वरूप प्रत्यूषवाज्ञनिनदैः शृणु मन्दिरातम् शीघ्रं प्रसीद सुगुणाकर दीनबन्धो श्रीरामदूत हनुमान् तव सुप्रभातम्। ॐ श्री आञ्जनेयस्वामि सुप्रभातं सम्पूर्णम्। उत्तिष्ठोत्तिष्ठ सामीरि पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिसार्दूलं कर्तव्यं भक्तपालनम्। उत्तिष्ठोत्तिष्ठ कीसेश उत्तिष्ठ विजयध्वजाः। उत्तिष्ठ हनुमान् वीर त्रैलोक्यं मङ्गलं कुरु। श्रीरामनाम जपसीदुरसप्रमोद सीतामनोहर पदाम्बुज भक्तियुक्त श्रीरामकार्य सफलीकृत कीर्तिसान्द्र श्रीरामदूत हनुमान् तव सुप्रभातम्। उत्तिष्ठ कीसपति रुग्मरुचिप्रदीप्त उत्तिष्ठ केसरी तनुज महोरुतेज। उत्तिष्ठ भक्तिजनपालनकाङ्क्षितात्मन् श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीकण्ठवीर्यजनिताद्भुतदेवमौले ओङ्काररूपमहितोन्मातशील षड्बीजवर्णललितामलदिव्यकीर्ते श्रीरामदूत हनुमान् तव सुप्रभातम्। क्रोडास्ववानरमृगेन्द्रकागेन्द्रकण्ठ पञ्चास्वभासखणशाश्वतदेवदेव पिङ्गाक्षवीणकृपामृतवारिरासे श्रीरामदूत हनुमान् तव सुप्रभातम्। रक्तपिशाच भयभूतमहर्तिनाश विद्यायुरैश्वर्यफलारिशयप्रदाता प्रत्यक्षदेव नरकामितपारिजात श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीललिताञ्जलिसमुद्भवरत्नदीपा कीशेषकेसरि महोदयपुत्ररत्न वायुर्वरात्मजमहर्णिसुराशिसेव्य श्रीरामदूत हनुमान् तव सुप्रभातम्। सापास्वशिष्य सकलान्तरवेदवेद्य सुग्रीवमित्रदशकण्ठमदावहर्तः सौमित्रजीवितताम्बुजपूर्णसोमा श्रीरामदूत हनुमान् तव सुप्रभातम्। उल्लङ्घ्य सिन्धुशिलिम्पममानतुल्यं सीतापतिविपुलशोकनिवारणनाद्यं विश्वशाकल्पितसमर्पितज्ञानमुद्र श्रीरामदूत हनुमान् तव सुप्रभातम्। भक्तार्तिदूरदुरितौषनिवारणनाड्याः मोक्षप्रदायकसुमन्त्रसुदिव्यमाना विश्वासभक्तजनवेष्टिततगेहदीपा श्रीरामदूत हनुमान् तव सुप्रभातम्। मौलिन्द्रदिव्यगणवेष्टितसन्निधाना बिल्वप्रसूनसमलङ्कितपादयुग्माः आश्रिक्प्रणामसुह असिस्वेकरुष्मा श्रीरामदूत हनुमान् तव सुप्रभातम्। नित्यं स्मरामि कपिनायकमूर्तिदूर्तं नित्यं स्मरामि रघुनाथपदारविन्दं नित्यं स्मरामि भवदीयमनोज्ञकीर्तिं श्रीरामदूत हनुमान् तव सुप्रभातम्। सन्दीप्तिहेमनिभवर्णतनुविलासा बालार्कसन्निभमुखाम्बुजदिव्यभासा मन्दारहरमणिहारसमञ्चिताङ्गा श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीस्पाराविन्दुनिपीडीकृतनीरजाताः तत्तुल्यमानितसुलोचनदृष्टिसौम्याः अस्मिन्नातेन कृपया पवमानसूनुः श्रीरामदूत हनुमान् तव सुप्रभातम्। अस्मित्कुटुम्बपरिपालनकाङ्क्षितात्मन् मां पाहि पाहि निरतं निजभक्तपोषा स्वीकार मां सदुपचारसुपूजनैष्य श्रीरामदूत हनुमान् तव सुप्रभातम्। उन्मील्य नेत्रयुगलं निजदासपोषं निर्मूल्य भक्तजनदैन्यमयूकपालिं सम्भाव्य मामकविचारविदूरकार्यं श्रीरामदूत हनुमान् तव सुप्रभातम्। प्रातर्नमामि शरणागतरक्षणाङ्कं दुर्वारशत्रुजनभीकरमूर्तिमन्तं अस्मिन्मनोकुमुदपूर्णशशाङ्करूपं श्रीरामदूत हनुमान् तव सुप्रभातम्। ब्रह्मेन्द्रदिक्पतिसुरासि महर्षयास्ते ब्रह्मात्मः सह सुभक्तमुनीन्द्रवर्य गेहन्तिकेति वहि पूजानवास्तु युक्ताः श्रीरामदूत हनुमान् तव सुप्रभातम्। ह्रीङ्काररूप अरुणाननविश्वरूप प्रत्यूषवाग्न्यनिनदैः शृणु मन्दिरातं शीघ्रं प्रसीद सुगुणाकर दीनबन्धो श्रीरामदूत हनुमान् तव सुप्रभातम्। ॐ श्री आञ्जनेयस्वामि सुप्रभातं सम्पूर्णम्। ॐ। पूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिसार्दूलं कर्तव्यं भक्तपालनम्। उत्तिष्ठोत्तिष्ठ कीसेश उत्तिष्ठ विजयध्वजाः। उत्तिष्ठ हनुमान् वीर त्रैलोक्यं मङ्गलं कुरु। श्रीरामनाम जपसीदुरसप्रमोद सीतामनोहर पदाम्बुज भक्तियुक्त। श्रीरामकार्य सफलीकृत कीर्तिसान्द्र श्रीरामदूत हनुमान् तव सुप्रभातम्। उत्तिष्ठ कीसपति रुग्मरुचिप्रदीप्ता। उत्तिष्ठ केसरी तनुज महोरुतेज। उत्तिष्ठ भक्तिजनपालन काङ्क्षितात्मन् श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीकण्ठवीर्यजनिताद्भुतदेवमौले ओङ्काररूपमहितोन्मातशील। षड्बीजवर्णललितामलदिव्यकीर्ते श्रीरामदूत हनुमान् तव सुप्रभातम्। क्रोडास्ववानरमृगेन्द्र कागेन्द्रकण्ठ पञ्चास्वभासखणशाश्वतदेवदेव। पिङ्गाक्षवीणकृपामृतवारिरासे श्रीरामदूत हनुमान् तव सुप्रभातम्। रक्तपिशाच भयभूतमहर्तिनाश विद्यायुरैश्वर्यफलारिशयप्रदाता। प्रत्यक्षदेव नरकामितपारिजात श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीललिताञ्जलिसमुद्भवरत्नदीपा कीशेषकेसरि महोदयपुत्ररत्न। वायुर्वरात्मज महर्णिसुराशिसेव्य श्रीरामदूत हनुमान् तव सुप्रभातम्। सापास्वशिष्य सकलान्तरवेदवेद्य सुग्रीवमित्रदशकण्ठमदावहर्तः। सौमित्रजीवितताम्बुजपूर्णसोमा श्रीरामदूत हनुमान् तव सुप्रभातम्। उल्लङ्घ्य सिन्धुशिलिम्पममानतुल्यं सीतापतिविपुलशोकनिवारणनाद्यं। विश्वशाकल्पितसमर्पितज्ञानमुद्र श्रीरामदूत हनुमान् तव सुप्रभातम्। भक्तार्तिदूरदुरितौषनिवारणनाड्याः मोक्षप्रदायकसुमन्त्रसुदिव्यमाना। विश्वासभक्तजनवेष्टिततगेहदीपा श्रीरामदूत हनुमान् तव सुप्रभातम्। मौलिन्द्रदिव्यगणवेष्टितसन्निधाना बिल्वप्रसूनसमलङ्कितपादयुग्माः। आश्रिक्प्रणामसुह असिस्वेकरुष्मा श्रीरामदूत हनुमान् तव सुप्रभातम्। नित्यं स्मरामि कपिनायकमूर्तिदूर्तं नित्यं स्मरामि रघुनाथपदारविन्दं। नित्यं स्मरामि भवदीयमनोज्ञकीर्तिं श्रीरामदूत हनुमान् तव सुप्रभातम्। सन्दीप्तिहेमनिभवर्णतनुविलासा बालार्कसन्निभमुखाम्बुजदिव्यभासा। मन्दारहरमणिहारसमञ्चिताङ्गा श्रीरामदूत हनुमान् तव सुप्रभातम्। श्रीस्पाराविन्दुनिपीडीकृतनीरजाताः तत्तुल्यमानितसुलोचनदृष्टिसौम्याः। अस्मिन्नातेन कृपया पवमानसूनुः श्रीरामदूत हनुमान् तव सुप्रभातम्। अस्मित्कुटुम्बपरिपालनकाङ्क्षितात्मन् मां पाहि पाहि निरतं निजभक्तपोषा। स्वीकार मां सदुपचारसुपूजनैष्य श्रीरामदूत हनुमान् तव सुप्रभातम्। उन्मील्य नेत्रयुगलं निजदासपोषं निर्मूल्य भक्तजनदैन्यमयूकपालिं सम्भाव्य मामकविचारविदूरकार्यं श्रीरामदूत हनुमान् तव सुप्रभातम्। प्रातर्नमामि शरणागतरक्षणाङ्कं दुर्वारशत्रुजनभीकरमूर्तिमन्तम् अस्मिन्मनोकुमुदपूर्णशशाङ्करूपं श्रीरामदूत हनुमान् तव सुप्रभातम्। ब्रह्मेन्द्रदिक्पतिसुरासि महर्षयास्ते ब्रह्मात्मः सह सुभक्तमुनीन्द्रवर्य गेहन्तिकेति वहि पूजानवास्तु युक्ताः श्रीरामदूत हनुमान् तव सुप्रभातम्। ह्रीङ्काररूप अरुणाननविश्वरूप प्रत्यूषवाज्ञनिनदैः शृणु मन्दिरातम् शीघ्रं प्रसीद सुगुणाकर दीनवन्दो श्रीरामदूत हनुमान् तव सुप्रभातम्। ॐ श्री आञ्जनेयस्वामि सुप्रभातं सम्पूर्णम्।